महाराज की जय। चलिए, समस्त जीवों की शांति के लिए हम लोग बड़े भक्ति भाव के साथ शांतिधारा करने के लिए जा रहे हैं और समस्त प्राणी गण भावना भाएंगे कि समस्त जीव सुखी रहें। और आज के शांतिधारा कर्ता परिवार है संदीप जैन जी, ग्रेटर नोएडा निवासी सा परिवार से, और इनके भी भविष्य उज्जवल के लिए कामना करते हैं और भगवान से प्रार्थना करते हैं कि जीवन समृद्धि बने और आगे चलकर अपने मोक्ष मार्ग पर प्रशस्त रहे। ऐसी मनोकामना के साथ शांतिधारा करने के लिए जा रहे हैं। ओम ओम नमः सिद्धेभ्यः श्री वीतरागाय नमः। ओम नमो हरते भगवते श्रीमते पास्तितंग्रह द्वादश कण परिवेष्टा शुक्ल ध्यान पवित्रा सर्वज्ञ शम्भे सिद्धा बुद्धा परमात्मने परम सुखाय त्रिलोकमयी व्याप्ता अनंत संसार चक्र परिमर्दना अनंत दर्शना अनंत ज्ञान अनंत सुखाय अनंत वीर्य त्रिलोक वसंकरा सत्य ज्ञान सत्य ब्राह्मणे धरणेन्द्र प्रणाम मंडता है ऋषि are का श्राव श्राव का प्रमुख चतुसंग उपसर्ग विनाशनाय घातिकरण विनाशनाय अघातिकरण विनाशनाय अपवादम छिन देव दे मृत्युम छिन दे अतिकामम रतिकामम क्रोधम पापम भैरम च सर्वोपसर्गम सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वाग्निभयं सर्वदुष्टभयं सर्वचोरभयं सर्वदुष्टभयं सर्वविघ्नभयं सर्वात्मचक्रभयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारं सर्वगजमारं सर्वसस्यमारं सर्वदेशमारं सर्वमहिषमारं सर्वधान्यमारं सर्ववृक्षमारं सर्वगुल्ममारं सर्वपत्रमारं।